अद्य चतुर्विंशत्यधिकद्विसहस्रतमस्य वर्षस्य सेप्टेम्बर् मासस्य सप्तविंशतिदिनाङ्कः। अहं पुण्यनगरं प्रति आगतवान्। इदानीं पुणे इति जनाः वदन्ति। अत्र सर्जा इति भोजनशाला अस्ति। सर्जा इति भोजनशाला लता मङ्गेश्कर् इति प्रसिद्धा सङ्गीतज्ञा प्रसिद्धायाः सङ्गीतज्ञायाः भोजनशाला एव। षड् नवतिः अधिक नवदशशततमे वर्षे 1996 तस्मिन् वर्षे हेममालिनी इति प्रसिद्धा अभिनेत्री अस्ति, तस्याः हस्तात् उद्घाटनम् अभवत् एतस्य भोजनशालायाः। आन्द् इति स्थानमस्ति पुणे मध्ये, आन्द् मध्ये अस्ति एतस्य भोजनशाला। बहु सम्यक् स्थानमेव भोजनशालायां। षड् अधिकशतं 106 अत्र जनाः आगत्य एकस्मिन् समये एव खादितुं शक्नुवन्ति। अत्र सस्यभोजनं असस्य इत्युक्ते नान् वेजिटेरियन् वेजिटेरियन् सर्वम् अत्र लभ्यते इति अहं श्रुतवान्। ये जनाः मधुपानं कुर्वन्ति तेषां कृते मधुपान व्यवस्था अपि अस्ति एव। फुल्लि फ्लेज्ड् बार् इस् आल्सो देर् इन् दिस् रेस्टोरेण्ट्। सम्यक् स्थानमेव। किञ्चित् भोजनस्य मूल्यं किञ्चित् अधिकम् इति अहं चिन्तयामि, किन्तु तावत् अधिकमपि नास्ति। इत्युक्ते सामान्यजनाः आगत्य अत्र न भोजनं कर्तुं शक्नुवन्ति, किन्तु एकवारम् आगत्य लता मङ्गेश्कर् महोदयायाः भोजनशाला अतः आगत्य भोजनं कर्तुं शक्नुवन्ति। महाराष्ट्रीय विभवाः सन्ति, विभवानि सन्ति। तदनन्तरं चैनीस् चीनदेशतः अपि विभवानि सन्ति अत्र विभवाः। मम कार्य सहकार्यकर्तारः एव अनुभवः नन्दकुमारः, तदनन्तरम् अशोकः, ते आगत्य मया सह आगत्य अत्र भोजनं कर्तुम् अस्माकं कार्यालयस्य कार्यार्थमेव अत्र आगतवान् अहम्। अतः आगत्य अत्र लघु चलनचित्रम् अहं स्वीकृतवान् एव। लता मङ्गेश्कर् महोदयायाः उपरि मम बहुमानमस्ति। तस्याः भोजनशाला इति श्रुत्वा, तस्याः संरम्भः इति श्रुत्वा अहं श्रुतवान् एव। लता मङ्गेश्कर् महोदयया प्राप्तम् अत्र बहवः अवार्ड्स् सर्वम् अत्र ते स्थापितवन्तः। सा भारतरत्नपुरस्कारमपि प्राप्तवती एव। द्वाविंशत्यधिकद्विसहस्रतमे वर्षे तस्याः निधनम् अभवत् लता मङ्गेश्कर् महोदयायाः। महोदयायाः हस्ताक्षरमेव अत्र दृश्यते, लता मङ्गेश्कर् महोदयायाः हस्ताक्षरमेव।